मंगलम सर्वपापो हरो हरि सर्वक्लेशो हरो हरि सर्वदुःखो हरो हरि सर्वाधा हरो हरि अत श्री कुसुम श्यामं पदमाघ्यवितवासदं कदम्बमालि नम कुसुमं ध्यायतव नास्ति दुर्गति नमस्कार कर वटुरूप स्मृति ब्रह्मा वटुरूप जनार्दन वटुरूप नीलकण्ठ सर्वहि वटुरूपकः चन्दनस्य महापुण्यं पवित्रपापनाशनं आपदां हरते नित्यं लक्ष्मीज्योति सर्वदा कान्ति लक्ष्मीज्योतिं सौख्या सौभाग्यं मधुरं ददातु चन्दनं नित्यं समधारयाम्यहम् हरिः ओम कर्मणयमारम्भ शुभाय भवतु मम सर्वमङ्गल्यमङ्गल्ये वरेण्यं वरदं शुभं नारायणम्